स्वागतं सर्वेषां कृते। प्रार्थनया आरम्भं कुर्मः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी, विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा। ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन्, संस्कृतस्य कृते यजन्, आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। वन्दे संस्कृतमातरम्। अस्तु। So today is the first class and yes. एकनिमिषम्। अस्तु। एकवारं पुनः स्मरणं कुर्मः। अनन्तरं शिक्षामध्ये ये भवन्ति तत् पश्यामः। अस्तु वा? प्रथमं विशेष्यविशेषणं वयं दृष्टवन्तः, पठितवन्तः। विशेष्यविशेषणभावः इत्युक्ते किं? विशेष्यम् इत्युक्ते यस्य पदस्य वैशिष्ट्यं भवति तदस्ति विशेष्यं। नामपदानि विशेष्यम् इति भवति। विशेषणं किं भवति? नामपदस्य वैशिष्ट्यं यत् वदति तद्भवति विशेषणम् इति। यथा उत्तमः बालकः पुस्तकं पठति इति भवति। अत्र बालकः इति नामपदं भवति, अतः सः विशेष्यं। बालकस्य वैशिष्ट्यं वदति उत्तमः इति, अतः उत्तमः इति विशेषणपदं भवति। अस्तु वा? अनन्तरं विशेषस्य यथा लिङ्गं वचनं विभक्ति भवति तथैव विशेषणस्य अपि भवति इति अपि वयं पठितवन्तः। यल्लिङ्गं यद्वचनं या च विभक्तिः विशेषस्य, तल्लिङ्गं तद्वचनं सा च विभक्तिः विशेषणस्य। विशेषस्य यत् लिङ्गं भवति तदेव लिङ्गं विशेषणस्य अपि भवति। यद्वचनं विशेषस्य भवति समानं विशेषणस्य अपि भवति। समानं विभक्ति अपि विशेषस्य यथा भवति तादृशमेव विशेषणस्य अपि भवति। यथा उत्तमः बालकः, उत्तमा बालिका, उत्तमं फलम् इति बालकः विशेष्यं भवति, उत्तमः विशेषणं भवति। अत्र बालकः पुल्लिङ्गे भवति, अतः उत्तमः अपि पुल्लिङ्गे भवति। बालिका इति स्त्रीलिङ्गे भवति, अतः उत्तमा अपि स्त्रीलिङ्गे भवति। फलम् इति नपुंसकलिङ्गे भवति, अतः उत्तमम् अपि नपुंसकलिङ्गे भवति। वचनं बालकः, उत्तमः बालकः। वचनं किम् अत्र? एकवचनं किल? एकवचनम्। उत्तमौ बालकौ द्विवचने भवति। उत्तमाः बालकाः बहुवचने भवति। विभक्ति उत्तमं बालकम् इति द्वितीया विभक्ति। उत्तमेन बालकेन, बालकेन इति तृतीया विभक्ति, अतः उत्तमेन अपि तृतीया विभक्तिमध्ये भवति। उत्तमाय बालकाय चतुर्थी विभक्तिमध्ये। अस्तु। विभक्तिभेदमपि समानरूपेण अस्ति। अनन्तरं विशेष्यविशेषणभावः, अत्र संख्यावाचकशब्दाः अपि विशेषणाः भवन्ति इति वयं दृष्टवन्तः। एक, एकं, द्वे,
त्रि चतुर् शब्दाः त्रिषु लिङ्गेषु भिन्नरूपाणि भवन्ति तेषां पञ्चतः त्रिषु लिङ्गेषु समानरूपं भवति इत्यपि वयं दृष्टवन्तः। पुल्लिङ्गे एकः, स्त्रीलिङ्गे एका, नपुंसकलिङ्गे एकम् इति भवति। द्वौ पुल्लिङ्गे, स्त्रीलिङ्गे द्वे, नपुंसकलिङ्गे द्वे। एकनिमिषम्। अस्तु, सारी, अत्र चत्वारः इति पुल्लिङ्गे, चतस्रः स्त्रीलिङ्गे, चत्वारि नपुंसकलिङ्गे। पञ्चतः समानं भवति, लिङ्गभेदं न भवति। पुल्लिङ्गे अपि पञ्च, स्त्रीलिङ्गे अपि पञ्च, नपुंसकलिङ्गे अपि पञ्च इति समानं 10 10 10 तादृशम्। अस्तु, पूर्णप्रत्ययान्तरूप शब्दाः अपि विशेषणं भवन्ति, यथा प्रथमः बालकः, प्रथमा बालिका, प्रथमं मित्रं तादृशं। 20तः तस्य रूपं कथं भवति? 20तमः इति पुल्लिङ्गे, 20तमी इति स्त्रीलिङ्गे, नपुंसकलिङ्गे 20तमम् इति भवति। तमः, तमी, तमम् इति तस्य रूपं भवति। अस्तु, एते विशेषविशेषणाः भवन्ति। अनन्तरं चिच्चनप्रयोगः अपि वयं दृष्टवन्तः। चिच्चनप्रयोगे किं भवति? चित् चन द्वयोः अर्थं समानं भवति। चिच्चन द्वौ अपि अव्ययशब्दौ स्तः। एतेषां योजनं केवलं किं शब्दस्य विविधरूपैः सह एव करणीयं। कश्चन, केचित्, काचन, कुत्रचित् इत्यादयः तस्य एक उदाहरणं भवति। किं शब्दः विशेषणशब्दः भवति, अतः तत् विशेषस्य लिङ्गं, वचनं, विभक्ति च अनुसरति। कदा वयं प्रयोगं कुर्मः चिच्चन प्रत्ययः? यत्र अनिश्चितार्थकत्वं सिद्ध्यति तत्र वयं चिच्चनप्रयोगः स्वीकुर्मः। अस्तु, छात्रा गच्छति। का छात्रा गच्छति? तस्य नाम किं? वयं न जानीमः। तादृशं यथा भवति तत्समये वयं चिच्चनप्रयोगं प्रयोक्तुं शक्नुमः। यथा काचित् छात्रा गच्छति। अस्तु, तादृशम्। अनन्तरं विधिलिङ्लकारः। विधिलिङ्लकारः सम्भावनार्थे, विध्यर्थे प्रयोक्तुं शक्नुमः। यथा सम्भावनार्थे इत्युक्ते गेस् अस्ति, वयं न जानीमः किं अस्ति वा न वा। सः आगच्छति, सः आगच्छति वा न वा वयं न जानीमः चेत् कथं वदामः? सः आगच्छेत्, तादृशं। सम्भावनार्थे वृष्टिः भवति वा न वा इति वयं न जानीमः चेत् तादृश समये वयं विधिलिङ्लकारः प्रयोक्तुं शक्नुमः। तादृशमेव विध्यर्थे इत्युक्ते आर्डर् करणीयमेव। एकं कार्यमस्ति, तत् करणीयमेव। तादृशसमये अपि वयं विधिलिङ्लकारः स्वीकर्तुं शक्नुमः। परस्मैपथी पठ् धातुरूपं कथं भवति? विधिलिङ्लकारे पठेत्, पठेतां, पठेयुः, पठेः, पठेतं, पठेत, पठेयं, पठेव, पठेम इति। आत्मनेपदी वन्द् धातुः कथं भवति? वन्देत, वन्देयातां, वन्देरन्।
वन्देथाः वन्देयाथां वन्देध्वं वन्देय वन्देवहि वन्देमहि तादृशम् अनन्तरं वयं कर्तरि कर्मणि भावे प्रयोगः अपि वयं दृष्टवन्तः कर्तरि प्रयोगे यत्र कर्तुः प्राधान्यं भवति तद्भवति कर्तरि प्रयोगः यथा बालकाः पाठं पठन्ति इति भवति अत्र पठन्ति इति बालकाः पठन्ति इति क्रियापदं बालकाः इति कर्तृपदम् एव अनुसरति कर्मणि प्रयोगे यत्र कर्म प्राधान्यं भवति अत्र कर्मपदं क्रियापदं कर्मपदम् अनुसरति यत्र बालकैः पाठः पठ्यते इति भवति पठ्यते इति क्रियापदं पाठः इति कर्मपदम् एव अनुसरति भावे प्रयोगः यत्र क्रिया भावम् एव सूचयति एतत् सर्वदा प्रथमपुरुषे एकवचने एव प्रयुज्यते यथा वृक्षेण कम्प्यते तादृशं वृक्षैः भवति चेदपि वृक्षैः कम्प्यते एव भावे प्रयोगे तादृशम् अनन्तरं कृदन्ताः अपि पठितवन्तः इक्तप्रत्ययः तव्यतनीयर् अन्य कानिचन कृदन्तप्रत्ययाः अपि पठितवन्तः अत्र त्रीणि विषयाः सन्ति सुबन्तः सुबन्तः इत्युक्ते किं का वदति नामपदं सुबन्तः इत्युक्ते नामपदं सम्यक् तस्य प्रातिपदिकं भवति वा धातु भवति वा प्रातिपदिकं भवति सम्यक् तिङन्तम् इत्युक्ते क्रियापदं तिङन्तं भवति कृदन्तम् इत्युक्ते किं धातु वदतु भगिनि धातु प्लस प्रत्यय एकः प्रत्ययः सम्यक् तद्भवति कृदन्तं क्रियापदतः वयं कृदन्तं भवति चेदपि तत् नामपदस्य एव समानं भवति किल यू टेक् कृदन्तास् इस् फॉर्म्ड यूजिंग kriyapadams only, isn't it? There's a kriyapadam, there's a dhatu, and then with that dhatu you add a pratyaya and a krudanta padam is formed. But this krudanta padam takes the form of what? It acts like noun only, right? It has all the 21 declensions. So we have already seen many such kridantas, isn't it? So today we will see in Siksha the first kridanta padam is Shatru Pratyayah. Okay, so we will see Shatru Pratyayah today. We'll start with this Shatru Pratyayah. So what is Shatru Pratyayah? Yatra karya dvayam samana samaye bhavati chet Shatru Pratyayah prayogam bhavati. Yatha, say for example, there are two work which is going on simultaneously. Okay, that is, one is not finished yet. One is not yet finished, but the second one is also going on. Say for example, I am eating. Okay, I am also watching the TV. Okay, I am eating and I am also watching the TV. So it means what? How do I say it in English? I am eating while I am watching TV, right? While watching TV, I am eating. So there are two work which is going on simultaneously. Eating is also going on and watching is also going on. So there are two actions which are going on simultaneously. Okay, usually in English you call it as the present continuous tense. एकं कार्यम् आरम्भम् अभवत् किन्तु
न समाप्तं तदा प्रत्ययस्य प्रयोगं भवति तत्र. अनन्तरं शत्रुप्रत्ययः is used only with parasmaipadi dhatu. It is used only with parasmaipadi dhatu. So what are the parasmaipadi dhatu? Like pat, lik, khad, drish, all these things are parasmaipadi dhatu. So shatrupratyaya is used only with parasmaipadi dhatu. For atmanepadi dhatu we don't use shatrupratyaya, we have the shanach pratyaya. Okay. So then Shatra Pratipadikam. How do we get the Pratipadikam for Shatra? So you have the Dhatu plus At. Dhatu, then At. When you join this At, you get the Shatra Pratyasya Pratipadikam. Okay, that Padasya Pratipadikam you get. So here Ish, It, R is there. Ish and R is like लोपः भवति तत्र. शकारः ऋकारस्य लोपः भवति. विशिष्टं किम्? अ इत् इति. So at, that is why dhatu plus at, like pat plus at becomes pathat. Pathat iti pratipadikam bhavati. Likh plus at likhat iti pratipadikam bhavati. Astu? This much is clear. So remember, in Shatra Pratyaya what is happening? Karyadvayam samana samaye chalati. Astu? So there are two things which are happening simultaneously. Then you have this Shatra Pratyaya. So in English when you use these words like while doing this, something is also happening. So that time we can use this Shatra Pratyaya. Okay. Next. So this much is clear. Then we will see next. So Shatra Pratyaya Trishu Lingeshu Bhavati. So in all the three lingas you can have it. Okay. In all the three. Like Pathat iti Pratipadikam Bhavati. Pullinge Pathan asti. Strilinge Pathanti. Napunsakalinge Pathat. Astu? So the Rupam becomes in Pullingam it is Pathan. In Strilingam it is Pathanti. Napunsakalingam it is Pathat. Okay. Shatra Pratyayanta Rupani Trishu Lingeshu Sapta Vibhakteshu Trishu Vachaneshu Bhavanti. So all the 21 declensions are there. So that is why it is there in all the Linga, Vibhakti and Vachana, which we will learn in the next class how it declines. Okay. So next, Shatra Pratyaya Pullinga Rupam Katham Prapnumah. So now we will start with the Shatra Pratyaya only for Pullinga Rupam. Okay, only for the Pullingam. So how do we get this? So this has got a very close relationship with the Latlakara Prathama Purusha Bahuvachana Rupam. Okay. So eka dhatu eka pratipadikam asti dhatu asti pat iti. Pat dhatoho Latlakara Prathama Purusha Bahuvachana Rupam katham bhavati? Pathanti iti bhavati. Pathanti iti pathan plus ti. Clear? So pathan plus ti. Ti lopah bhavati. Pathan eva shatranta rupam bhavati. Okay. Samanam likh bhavati chet likhanti iti bahuvachana rupam latlakare bhavati. Tatra likhan adhikam ti. Atra likhan eva शिष्यते. शत्रंत रूपम लिखन इति भवति. चि इति चिनोति इति भवति किल. लट्लकार प्रथम पुरुष बहुवचनं कथं भवति? चिन्वन्ति इति भवति. अत्र चिन्वन्ति कथं भवति? चिन्वन् अधिकं ति. चिन्वन्
भवति शत्रन्तरूपम् अस्तु वा दिस् इस् क्लियर् this will make it easy for you to get the pullinga roopa okay so here it becomes patan patantau patantah likhan likhantau likhantah iti roopam bhavati prathama purushah prathama purusha roop sorry prathama vibhakti roopam पठन् पठन्तौ पठन्तः लिखन् लिखन्तौ लिखन्तः इति भवति अस्तु इस् दिस् क्लियर् टु आल् शत्रुप्रत्ययः बेसिक्स् आर् क्लियर् Yes, ma'am. कोदै भगिनी आं भगिनि अस्तु अत्र so we'll do a few you will come to know we'll see some examples and then some exercises you will be much more clear with this so here you can see balakah patati so how do we use kada prayogam kurmah balakah patati balakah likhati बालकः पठति समानसमये सः किं करोति लिखति अपि अस्तु वा अत्र तस्य एकवाक्ये कथं लिखामः बालकः पठन् लिखति द बॉय रीड्स while writing okay so पठन् लिखति so he is reading at the same time he is also writing so बालकः पठति बालकः लिखति समानसमये कार्यद्वयं करोति एकवाक्ये कथं लिखामः बालकः पठन् लिखति पठन् इति शत्रन्तप्रयोगं भवति अत्र बालकः स्मरति बालकः वदति का वदति वदतु कोदे भगिनी बालकः स्मरन् वदति सम्यक् बहु सम्यक् बालकौ खादतः तौ चलनचित्रं पश्यतः विजया भगिनी वदतु बालकौ खादन्तौ हा चलनचित्रं पश्यन्ति बहु सम्यक् अत्र द्विवचने भवति अतः बालकौ खादन्तौ चलनचित्रं पश्यतः इति बालकाः चलन्ति ते गायन्ति आं पद्मा भगिनी वदतु बालकाः चलन्तः गायन्ति सम्यक् तथैव ओके we'll do these exercises are given in the book abhyasah we'll do that अस्तु पतति इति भवति तस्य बहुवचनरूपं भवति पतन्ति शत्रन्तप्रति रूपं भवति पुल्लिङ्गरूपं पतन् इति तादृशं भवन्तः वदन्तु क्रीडति किं भवति क्रीडति वदतु आं वदतु विजया भगिनी क्रीडति क्रीडन्ति क्रीडन् सम्यक् बहु सम्यक् नमति नमन्ति नमन् सम्यक् अनन्तरं कोदे भगिनी वदतु द्वयोः भवति वदतु गच्छति गच्छन्ति गच्छन् सम्यक् पश्यन्ति पश्यन् बहु सम्यक् अनन्तरं पद्मा भगिनी वदतु धावति मिलति धावन्ति धावन् मिलन्ति मिलन् करेक्ट् अस्तु यच्छति मीरा भगिनी वदति वा आं भगिनि वदतु यच्छति यच्छन्ति यच्छन् स्मरति स्मरन्ति स्मरन् सम्यक् वहति ताडयति विजया भगिनी वदतु
वहन्ति वहन् हम्म, ताडयति ताडयन्ति ताडयन् सम्यक्, बहु सम्यक्. कोदे भगिनी. नृत्यति नृत्यन्ति नृत्यन् हम्म, भजति भजन्ति भजन् सम्यक्. आ, दण्डयति दण्डयन्ति दण्डन् दण्डयन् हम्म, कुप्यति कुप्यन्ति कुप्यत् कुप् किं भवति? कुप्यति कुप्यन्ति कुप्यत् कुप्यन् पुल्लिङ्गरूपं भवति किल, कुप्यन् एव भवति. प्रविशति अपि वदतु भगिनि. प्रविशति प्रविशन्ति प्रविशन् सम्यक्. एतावता स्पष्टं किल. अनन्तरम् अत्र शिशुः धावति पतति. अत्र कथं भवति? एकवाक्यम्. ओके, वाक्यानि परिवर्तयत इति दत्तमस्ति. शिशुः धावन् पतति इति भवति. अनुजः आगच्छति वदति. आम्, वदतु कोदे भगिनी. अनुजः आगच्छन् वदति अनुजः आगच्छन् वदति. सम्यक्. अनन्तरं विजया भगिनी. पिता पश्यति पृच्छति. पिता पश्यन् पृच्छति सम्यक्, बहु सम्यक्. राघवः जिघ्रति तुष्यति. पद्मा भगिनी. राघवः जिघ्रन् आ, तुष्यति सम्यक्. मीरा भगिनी. श्रीनिवासः वादयति नृत्यति. श्रीनिवासः वादयन् नृत्यति. सम्यक्, वादयन् नृत्यति. सम्यक्. रजकः क्षालयति पश्यति. विजया भगिनी. रजकः क्षालयन् पश्यति क्षालयन् पश्यति. सम्यक्. बालकः इच्छति स्पृशति. कोदे भगिनी. बालकः इच्छन् स्पृशति स्पृशति. बहु सम्यक्. पद्मा भगिनी. शिक्षकः पाठयति लिखति. शिक्षकः पाठयन् लिखति सम्यक्. मीरा भगिनी. कृष्णः चोरयति चिन्तयति. कृष्णः चोरयन् चिन्तयति. बहु सम्यक्, बहु सम्यक्. अस्तु, अनन्तरम् अत्र एकवाक्ये प्रयोगं करणीयं. युवकाः यानं चालयन्ति सम्भाषणं कुर्वन्ति. अत्र कथं भवति? युवकाः यानं चालयन्तः सम्भाषणं कुर्वन्ति. तादृशं. वदतु. व्याघ्राः हरिणं पश्यन्ति शीघ्रं धावन्ति. का वदति? वदतु विजया भगिनी. व्याघ्राः हरिणं पश्यन्तः शीघ्रं धावन्ति व्याघ्राः हरिणं पश्यन्तः शीघ्रं धावन्ति. बहु सम्यक्. पद्मा भगिनी. अर्चकाः मन्त्रं वदन्ति अर्चनां कुर्वन्ति. अर्चकाः मन्त्रं वदन्तः अर्चनां कुर्वन्ति बहु सम्यक्. धीवराः जालं प्रसारयन्ति गीतं गायन्ति. का वदति? कोदे भगिनी वदतु. धीवराः जालं प्रसारयन्तः गीतं गायन्ति बहु सम्यक्. बालकाः आसन्दे उपविशन्ति पुस्तकं स्वीकुर्वन्ति. मीरा भगिनी. बालकाः आसन्दे उपविशन्तः पुस्तकं स्वीकुर्वन्ति. बहु सम्यक्. तरुणाः धनं सम्पादयन्ति
आनन्दम् अनुभवन्ति. विजया भगिनी. धनं सम्पादयन्तः आनन्दम् अनुभवन्ति. बहु सम्यक्, सरलमेव. अध्यापकाः पाठं बोधयन्ति, प्रश्नान् पृच्छन्ति. पद्मा भगिनी. अध्यापकाः पाठं बोधयन्तः प्रश्नान् पृच्छन्ति. बहु सम्यक्. अनन्तरं कोदे भगिनी अत्र प्रथम वाक्यं पश्यतु. व्याघ्राः हरिणं पश्यन्ति शीघ्रं धावन्ति इति भवति किल. एकवचने वदतु. व्याघ्रः हरिणं पश्यन् शीघ्रं धावति. शीघ्रं धावति. सम्यक्. तादृशं पद्मा भगिनी वदतु. द्वितीयः. अर्चकः मन्त्रं वदन् अर्चनं करोति. सम्यक्, करोति. मीरा भगिनी. धीवराः. एकवचने वदतु. धीवरः जालं प्रसारयन् गीतं गायति. सम्यक्. अनन्तरं विजया भगिनी वदतु. बालकाः आसन्दे उपविशन्ति पुस्तकं स्वीकुर्वन्ति. बालकः आसन्दे उपविशन् पुस्तकं स्वीकरोति. बहु सम्यक्. कोदे भगिनी. तरुणाः. तरुणः धनं सम्पादयन् आनन्दम् अनुभवति. बहु सम्यक्. पद्मा भगिनी. अध्यापकः पाठं बोधयन् प्रश्नान् पृच्छति. सम्यक्. बहु सम्यक्. स्पष्टं वा शत्रुप्रत्ययः कथं भवति इति. एकवचनं. सुलभमेव. प्रथमपुरुषः. वाक्यानि लट् लकार एव सन्ति वा महोदय. इदानीं तु तथैव भवति. अग्रे वयं पश्यामः कथं भवति इति. इदानीं तु एतदेव. So this is clear, right? For everybody this much is clear. So just keep practicing. In the next class we will see a little more. We will start with sandhi and also shatra pratyayah. Okay, today we will have a very short class only. Next class we will have a proper we will have sandhi and we will also have shatra pratyayah. Okay, so that is it. Any doubts if you have, you can ask. भगिनी धातु प्रातिपदिकं भेदः किं भगिनी. धातु इत्युक्ते पठ् इति धातु भवति किल. पठ् इति पठति इति क्रियापदं भवति तत्र. सो फ्रम् द धातु यू गेट् क्रियापदं. पठति. लिख् इति धातु भवति लिखति इति भवति. किन्तु रामः इति राम इति प्रातिपदिकं भवति. तदा यू गेट् ओन्ली द नौन्स्, द नौन् फॉर्म्स्. रामः, रामौ, रामाः, all these things are noun forms. Subantapadaani bhavanti. So you get only that using the pratipadikam. So for Rama Shabda, what is that? Rama is the pratipadikam. So that is not a kriya. There is no verb over there. But when you see pat, lik, drish, pib, pach, all these things are kriya padam. So for kriya padam you have the dhatus. But for the nama padam you have the pratipadikam. That is what it is. धन्यवादः. अस्तु. परिचय क्लासेस् Pardon me भगिनी. परिचय क्लासेस् शान्तिमन्त्रं वदामः. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ॐ शान्ति शान्ति शान्तिः.
हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ हरि ओं तत्सत्